अमृतहस्ताय विद्महे महाशक्तिनेत्राय धीमहि तन्नो अप्पाजि प्रचोदयात्। सुवर्णदृष्टिम् कुरु मे गृहे श्री सुधान्यवृद्धिम् कुरु मे गृहे श्री कल्याणवृद्धिम् कुरु मे गृहे श्री विभूतिवृद्धिम् कुरु मे गृहे श्री सुवर्णवृष्टिम् कुरु मे गृहे श्री सुधान्यवृद्धिम् कुरु मे गृहे श्री कल्याणवृद्धिम् कुरु मे गृहे श्री विभूतिवृद्धिम् कुरु मे गृहे श्री सुवर्णवृष्टिम् कुरु मे गृहे श्री सुधान्यवृद्धिम् कुरु मे गृहे श्री कल्याणवृद्धिम् कुरु मे गृहे श्री विभूतिवृद्धिम् कुरु मे गृहे श्री लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु। ॐ शान्ति शान्ति शान्तिः। हरि ओम् तत्सत्। सर्वं श्री जगदम्बार्पणमस्तु। सर्वं श्री गुरुचरणार्पणमस्तु।